नमस्कारः। संस्कृत संभाषण तत्परेभ्यः आबालवृद्धेभ्यः अस्माकं प्रियदर्शकेभ्यः वार्तावल्याः नूतनेऽस्मिन् अंके स्वागतमस्तु। अहमस्मि गवीशद्विवेदी। अहं चास्मि ऋचा। प्रियदर्शकाः, विशेषतः बालदर्शकाः, भवतां कृते तु समर्पितोऽयम् अङ्कः। यतः नवम्बर् मासस्य 14 दिनाङ्कः खलु बालदिवसः, अतः अस्माकं प्रियबालदर्शकानां प्रियस्थलात् बालभवनात् प्रस्तूयते अयम् अङ्कः। गवीशः नैसर्गिकरूपेण सुकोमलमतीनां बालानाम् उपरि अस्माकं प्रभावः परिलक्ष्यते एव। नूनम् अस्माकम् अद्यतनं सुभाषितमपि बालविषयकः एव। वाचनं ज्ञानदं बाल्ये तारुण्यशीलरक्षकं वार्धक्ये दुःखहरणं हितं सद्ग्रन्थवाचनम्। बाल्यकाल में स्पष्ट उच्चारण पूर्वक अध्ययन से समुचित ज्ञानार्जन होता है और युवावस्था में यही चरित्र का निर्माण करने वाला होता है। वृद्धावस्था में इसके ही प्रभाव से दुखों का शमन होता है। निश्चित ही पुस्तक अध्ययन सदा ही कल्याणकारी होता है। Reading provides knowledge in childhood. It protects our character in adulthood and removes sorrow in old age. Indeed, reading a good book is always beneficial. दर्शकाः, बालवत् जिज्ञासवो भूत्वा जानीमः प्रवाहिवार्ता माध्यमेन दैशिकं वैदेशिकं च घटनाक्रमम्। भ्रष्टाचारम आतंकवादम अवैधनम अथ च कीर्तक मुद्रापत्र कदाचारम विरुद्ध निर्णायकं समाघातम आचरता प्रधानमन्त्रिणा नरेन्द्र मोदिना 500 सहस्रस्य च रूप्यकाणां मुद्रापत्राणां प्रचलनं समापयितुं घोषणा विहिता। 500 सहस्रस्य च रूप्यकमुद्रापत्राणां प्रचलन समाप्तेः घोषणानन्तरं भारतीय रिजर्व बैंकेन इमानि मुद्रापत्राणि नूतनस्वरूपेण प्रवर्तितानि। सममेव रिजर्व बैंकेन पुरातन मुद्रापत्राणि आगामि वर्षे मार्च मासस्य अन्तिमतिथिं यावत् परिवर्तयितुं समयः प्रदत्तः अस्ति। सम्प्रति परिचयपत्रेण सह 400 रूप्यकाणां पुरातन मुद्रापत्राणां नूतन मुद्रापत्रेषु परिवर्तनस्य प्रावधानं विहितम्। अपरञ्च एटीएम इति यान्त्रिक धन प्राप्ति सुविधया 200 रूप्यकाणि वित्तलेखातश्च 10,000 रूप्यकाणि निष्कासयितुं शक्यन्ते। भारत जापानयोर्मध्ये नैकेषु महत्त्वाधायि सन्धिपत्रेषु हस्ताक्षरं विहितम्। उभयोर्देशयोर्मध्ये पारमाणविक शक्तेः शान्तिपूर्णम् उपयोगम् आदाय असैन्य परमाणु सन्धिः हस्ताक्षरितः। प्रधानमन्त्रिणा नरेन्द्र मोदिना अयं सन्धिः स्वच्छोर्जा सहभागिता निर्माणस्य सम्बन्धेषु एकः ऐतिहासिकः पदक्षेपः ख्यापितः। भारतं ब्रिटेन देशं चान्तरा नवदिल्ल्यां 2 सन्धिपत्रे हस्ताक्षरिते। प्रधानमन्त्रिणं नरेन्द्र मोदिनाम् अथ च ब्रिटेन प्रधानमन्त्री थेरेसा मे वर्यामन्तरा सम्पन्न प्रतिनिधि मण्डल स्तरीय सम्भाषणानन्तरम् उभयोर्देशयोर्मध्ये प्रथमः सन्धिः व्यापार सुलभतां, द्वितीयः सन्धिश्च बौद्धिक सम्पद अधिकारम् अधिकृत्य सम्पन्नः। राष्ट्रीय राजधानी क्षेत्रे वायु प्रदूषणम् अपायस्तरं प्राप्तम्। वातावरणं परितः धूलिकणाः महता प्रमाणेन वर्धिताः। परिणामतः जनैः श्वासग्रहणे समस्याः अनुभूताः। धूल्यपसारणं विधाय मार्ग वृक्षपादपाः जलाभिषिक्ताः। बांग्लादेशस्य ब्राह्मणबड़िया जनपदे अल्पसंख्यक हिन्दवः कैश्चित् अज्ञातजनैः आक्रान्ताः। बहुषु स्थलेषु तेषां भवनानि भञ्जितानि, मन्दिराणि च खण्डितानि। ऑस्ट्रेलियास्थ सिडनी संस्कृत विद्यालय संस्थापनायाः 10 वर्षमालक्ष्य समायोजिते समारोहे भारतीय सामुदायिके संस्कृत प्रेमिभिः युवभिः विद्यार्थिभिश्च 10 मानोत्सव समारम्भः इत्याख्यः संस्कृत भाषाधृतः संस्कृत कार्यक्रमः एकः समुश्रितः। गवीश, मदीयं मतमिदं यत् देशेषु विदेशेषु च सर्वत्र संस्कृतवार्तानां प्रसारो भवेत्। मतम् अपि च विदेशेषु अनेन अहं स्मरामि संयुक्तराज्यसङ्घीयम् अमेरिकीयं मतदानम्। संयुक्तराज्यामेरिकीयः प्रतीक्षितः राष्ट्रपतिनिर्वाचनपरिणामः समागतः, यत्र हि रिपब्लिकन् इति दलस्य प्रत्याशिना डोनाल्ड ट्रम्पेण डेमोक्रेटिक दलीयां प्रत्याशिनीं हिलेरी क्लिण्टनं पराजित्य ऐतिहासिको विजयोऽधिगतः। एतद् विजयश्री समर्जनेन डोनाल्ड ट्रम्पः साम्प्रतम् अमेरिकायाः 45 राष्ट्रपतिः संवृत्तः।
अमेरिकायां राष्ट्रपतिपदाय सम्पन्ने निर्वाचने रिपब्लिकन् इति दलस्य प्रत्याशी डोनाल्ड ट्रम्पः डेमोक्रेटिक् दलीयां प्रत्याशिनीं हिलरी क्लिण्टनम् 18,200 प्रतिनिधिमतदानानि विरुध्य 89,200 मतदानैः पराजितवान्। अनुविजयं स्वीये आद्ये सम्बोधने ट्रम्पो भाषत यत् स कृत्स्नानाम् अमेरिकीयवासिनां राष्ट्रपतिर्वर्तते। एवमुक्त्वा असौ सम्भवतः नैर्वाचनिकप्रचारावधौ उत्पन्नां कटुतां न्यूनीकर्तुं प्रयतमानः इव लक्षितः। I say it is time for us to come together as one united people. It's time. I pledge to every citizen of our land that I will be president for all Americans, and this is so important to me. For those who have chosen not to support me in the past, of which there were a few people, I'm reaching out to you for your guidance and your help so that we can work together and unify our great country. ट्रम्पस्य राष्ट्रपतित्वरूपविजयश्रीसमवाप्तेः पश्चात् न्यूयार्कस्थे तदीयमुख्यालये समुल्लासविलासः सम्प्रसृतः। ट्रम्पस्य समर्थकैः विजयोद्घोषाः गुञ्जायिताः। 70-वर्षीयेण ट्रम्पेण ओहायो, पेन्सिल्वानिया, फ्लोरिडा, टेक्सास्, उत्तर कैरोलिना प्रभृतिषु राज्येषु उत्कृष्टतरं प्रदर्शनं विधाय निर्वाचनसर्वेक्षणानां मिथ्यात्वं प्रमाणीकृत्य व्हाइट हाउस इत्यस्य गौरवमयं राष्ट्रपतिपदं स्वायत्तीकृतम्। डोनाल्ड ट्रम्पेण न्यगादि यद् अमेरिकायाः आर्थिकविकासमितेः द्विगुणीकरणं तदीयं मुख्यं लक्ष्यं वर्तते। तेनेदम् अपि प्रोक्तं यद् न हि किमपि लक्ष्यं स्वप्नो वा सामर्थ्यात् पारे वर्तते। अनुविजयश्रियं ट्रम्पेण पितरौ स्वीयान्यान् कृत्स्नपारिवारिकांश्च सदस्यान् प्रति कार्तज्ञं प्रकटीकृतम्। राष्ट्रपतिः प्रणब मुखर्जी, प्रधानमन्त्री नरेन्द्र मोदी च संयुक्तराज्यामेरिकीय राष्ट्रपतित्वेन निर्वाचितं डोनाल्ड ट्रम्पं वर्धापितवन्तौ। अत्रान्तरे अमेरिकायाः नैकेषु नगरेषु ट्रम्प विरोधि प्रदर्शनानि दृग्गोचरीभूतानि। बहुषु स्थलेषु च हिंस्रघटनाः अपि दृष्टिपथम् आयाताः। इदं तावत् प्रतिक्षणीयं भविष्यति यद् एकेन अर्बुदपतिव्यवसायिरूपेण साफल्यान्वितो डोनाल्ड ट्रम्पः विश्वस्य बृहत्तमलोकतान्त्रिकराष्ट्रस्य राष्ट्रपतिरूपेण कथङ्कारं साफल्यं समवाप्स्यति इति। अस्यां मतदानस्पर्धायां तु विजयतां गतः डोनाल्ड ट्रम्पः। परं गवीश, नाटकादिस्पर्धासु विजयं कः प्राप्नोति? विजयश्रीः विजयं तु स एव लभते यः नाटकपात्राणाम् अभिनयं न केवलं नटति अपितु तत् आत्मसात् करोति, तादात्म्यं स्थापयति। परं किमर्थं पृच्छति भवती? किं न जानाति भवान्? अचिरमेव लेडी श्रीराम महाविद्यालये दिल्ली संस्कृत अकादमी पक्षतः एकाङ्की नाटकस्य आयोजनम् अभूत्। पश्यामस्तावत् तद्गतमेव वृत्तमेकम्। दिल्ली संस्कृताकादम्या एकांकी संस्कृत नाटक प्रतियोगिता दिल्ली विश्वविद्यालयस्य लेडी श्रीराम महाविद्यालये आयोजिता। अत्र हि दिल्ली विश्वविद्यालयस्य विविध महाविद्यालयानां युव छात्रैः सोत्साहं प्रतिभागः गृहीतः। क्षेत्रे अस्मिन्नपि तैः स्वप्रतिभा दर्शिता। अस्मिन् नाटके प्रतिभागं गृहीत्वा वयं बहु आनन्दम् अनुभवामः। अस्माकम् उत्साहः इतोपि वर्धते। वयं कर्णभारं नाटकं कृतवन्तः। अस्मिन् नाटके अहं भटस्य भूमिकायाम् अस्मि। युव छात्राणां प्रोत्साहनं वर्धयितुं दिल्ली संस्कृताकादम्या सर्वाणि अपि दलानि पुरस्कारैः सभाजितानि। अत्र हि प्रथमपुरस्कारः लेडी श्रीराम महाविद्यालयेन, द्वितीयपुरस्कारः श्यामा प्रसाद मुखर्जी महाविद्यालयेन, तृतीयपुरस्कारः संस्कृतविभागेन, चतुर्थपुरस्कारश्च राजधानी महाविद्यालयेन अधिगतः। लेडी श्रीराम महाविद्यालय पक्षतः अस्माभिः बोधायन विरचित भगवदज्जुकम् इति प्रस्तुतम् आसीत्। अस्माकं छात्राणां मध्ये महत् उत्साहः वर्तते।
इतोपि उत्साहः वर्धिष्यते, पुरस्कारमपि प्राप्स्यन्ति। अस्माकं छात्राणां मनसि न कीदृशमपि चिन्ता, भयम् इत्यादिकं संस्कृतम् आश्रित्य न वर्तते। बहु उत्साहः वर्तते। प्रतियोगितायाम् अस्यां न केवलं पुरातननाटकानि अपि तु आधुनिकविषयेषु अपि अभिनयः कृतः। चिरनवीना संस्कृतभाषा संस्कृताकादम्या आयोजितायां संस्कृतनाटकप्रतियोगितायां युवजनानाम् उत्साहः, अनुरागः साक्षादेव द्रष्टुं शक्यते। इयं भाषा न केवलं धर्मस्य भाषा, न केवलम् आध्यात्मस्य भाषा, अपि तु जनसामान्यानां भाषा इयं वर्तते। वार्तावल्यै ज्योतिः, DD न्यूस्। अवसरः खल्वयमस्माकम् आत्मानं दर्शयितुं न भेतव्यं। भो राजन् गवीश, नाटकावबोधनाय संस्कृतदक्षतायै च सर्वप्रथमं गुरोः आवश्यकता भवति। गुरुः सत्यमेव उक्तञ्च अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। दर्शकाः, अस्मदीयत्रिज्याप्रभागे अद्य मिलामो वयं विविधविद्यापारङ्गतेन संस्कृतसंस्कृतिसमाराधकेन गुरुवर्येण प्रोफेसर् रामकरण शर्म महोदयेन सह। मान्य महोदय, DD न्यूज वार्तावली पक्षतः भवतां हार्दं स्वागतं व्याहरामि। धन्यवादाः। महोदय, भवान् आधुनिक संस्कृत साहित्यकार्येषु मूर्धाभिषिक्तः। प्रोच्यते यत् साहित्यं समाजस्य दर्पणो भवति, परन्तु किमेतद् उचितमस्ति यत् संस्कृतसाहित्यम् अपि दर्पणत्वेन एव वर्तेत? न केवलं दर्पणत्वेन, अपि तु आदर्श पक्षः अपि अस्माकं परम्परायां महत्त्वपूर्णः वर्तते। आदर्शपक्षः तो साहित्यं तथा निर्मेयं यथा यथार्थस्यापि वर्णनं भवेत्, तत्र आदर्शपक्षोऽपि न विस्मर्येत। नूनं संस्कृतभाषायाः काव्यकाराणां पुरतः एकं महत् कठिनं समाह्वानमस्ति यत् ते छन्दोबद्धरचनायै विवशीक्रियन्ते। भवान् काव्यकारत्वेन कथं पश्यति एतत्? गद्यपद्ययोः नास्ति कश्चन भेदः। अस्तु, किन्तु यद्भवति ज्ञेयं तत्र भवति सनातनता। अहं दर्शकान् बोधयितुम् इच्छामि यत् अयम् आचार्यः न केवलं शास्त्रस्य सागरः, अपि तु अधुना 90 वर्षदेशीयोऽयं जनः साम्प्रतमपि आधुनिकसंसाधनैः सङ्गणकादिमाध्यमैः विदेशस्थान् जनान् पाठयति। भवान् कथं तान् पाठयति तद्विषये किञ्चित् वदतु। अहमस्मि आजीवनं संस्कृतविद्यार्थी। एवं साधारणतया ईमेल माध्यमेन, स्काइप माध्यमेन अस्तु, जनाः ये अधिजिगांसवः सन्ति, ये अध्येतुम् इच्छन्ति, तेपि नमस्कार्याः वस्तुतः। महोदय, वयं ज्ञातुम् इच्छामः यत् वैदेशिकजनानां संस्कृत अध्ययनं प्रति कीदृशः दृष्टिकोणः वर्तते? भारते तु अजिज्ञासवोऽपि पठन्ति संस्कृतम्। एवं, किन्तु तेषां श्रद्धा अपरिमेया भवति। ये संस्कृतम् अधीयते एवं, ते वस्तुतः निष्ठावन्तः संस्कृतविद्यार्थिनः भवन्ति। एवं, एकया विद्यार्थिन्या तु एवं कथ्यते यत् यदापि मम शिरोवेदना भवति अस्तु, तदाहं पाणिनीयानि
सूत्राणि कानिचित् पठामि अस्तु तेनैव मम शिरोवेदना हृता भवति। अस्तु, पाणिनीयसूत्राणां पाठेन स्मरणेन स्मरणेन एवम्। आचार्य, अहं प्रष्टुमिच्छामि यत् क्वचित् संस्कृतभाषा भारोपीयभाषाणां भाषावैज्ञानिकदृशा भारोपीयभाषाणां जननित्वेन प्रतिपाद्यते, परं क्वचित् च ग्रीक् लैटिन् संस्कृतभाषात्रयी भगिनीभाषात्वेन प्रतिपाद्यते। किमत्र याथार्थ्यम्? इदं प्राथम्येन यत् उभयविधाः सन्ति विद्वांसः। अस्तु अस्तु। बट कृष्णघोष सदृशेन विदुषा इदं प्रतिपादितं यत् संस्कृतमेव जनकं सर्वासामपि यूरोपीयभाषाणाम्। एवं। बट कृष्णघोषेण एकः ग्रन्थः विरचितः अत्र विषये। अस्तु। यतः वैदेशिकीषु भाषासु एवं सघोषः महाप्राणः न लब्धुं शक्यते। अस्तु अस्तु। मयैव भाभी इत्यस्य उच्चारणार्थं बहु प्रयतितं यत् ते स्पष्टम् उच्चारयन्तु, किन्तु ते बहि अस्तु इत्युक्तं पुनः पुण्येन। अस्तु। बहि अस्तु। भाभी। आचार्य, अन्ते वयं ज्ञातुमिच्छामः यत् भवान् सम्प्रति साक्षाद्रूपेण अथवा मार्गदर्शकत्वेन कासां वा संस्थानां च मार्गनिर्देशनं कुरुते। मया अध्यापितं कोलम्बिया विश्वविद्यालये न्यूयॉर्कस्थे, एवं ततश्च शिकागो विश्वविद्यालये, एवं ततश्च कैलिफोर्निया विश्वविद्यालये। इदानीम् अहं सम्बद्धः पेन्सिल्वानिया विश्वविद्यालयेन सह। एवम्। अहं प्रवर्तकः अस्मि राष्ट्रीयसंस्कृतसंस्थानस्य। एवं। मन्दाकिन्याः स्थापने मया उद्योगः कृतः। एवं। स्वस्तिवाचनेन सह अपि अहं सम्बद्धः, औपचारिकतया सम्बद्धः। एवम्। आचार्य, भूरि भूरि धन्यवादाः। धन्यवादाः। ऋचे अद्भुतमस्ति गुरोः कार्यं, प्रशंस्या च तस्य निष्ठा, यद् एतावती वयसि अपि असौ संस्कृतपाठनाय समुद्यतः। गवीश, सम्प्रति तु भट्टगुरोः कक्षायां चलावः, सोऽपि अतीव पाठनप्रियः। एहि नमस्कारः। अद्य पुनः वार्तावल्याः संस्कृतशिक्षणकक्षायां भवतीनां च हार्दं स्वागतं। पूर्वतनपाठेषु कारकाणां विभक्तीनां च अभ्यासः जातः। अद्य पुनः आदौ तस्यैव अभ्यासः। भवान् अत्र आगच्छतु, भवती अपि अत्र आगच्छतु। एषः छात्रः, एषः कः? एषा छात्रा, एषा का? अहं श्लोकं पठामि, भवन्तः अपि वदन्तु। छात्रः पठति कक्षायां, छात्रं प्रेरयति प्रभुः, छात्रेण सह छात्रास्ति, छात्राय संस्कृतं प्रियं, छात्रात् पुस्तकमानीतं, छात्रस्य लेखनी शुभा, छात्रे सन्ति गुणा भूयः, हे छात्र पठ सर्वदा। कक्षायां कः पठति? कं प्रेरयति प्रभु? प्रभु कं प्रेरयति? छात्रं प्रभु प्रेरयति। केन सह छात्रास्ति?
बहु सम्यक्। कस्मै संस्कृतं प्रियं? छात्राय संस्कृतं प्रियं। कस्मात् पुस्तकम् आनीतं? कस्य लेखनी शुभा? कस्मिन् गुणाः सन्ति भूयः? एवमेव स्त्रीलिंगे छात्रा पठति कक्षायां छात्रां प्रेरयति प्रभु छात्रया सह छात्रोऽस्ति छात्रायै संस्कृतं प्रियं छात्रायाः पुस्तकमानीतं छात्राया लेखनी शुभा छात्रायां च गुणा भूयः हे छात्रे पठ सर्वदा बहु शोभनम्। कक्षायां का पठति? प्रभु कां प्रेरयति? प्रभु छात्रां प्रेरयति। कया सह छात्रोऽस्ति? छात्रया सह छात्रोऽस्ति। कस्य संस्कृतं प्रियं? कस्याः पुस्तकम् आनीतं? कस्याः लेखनी शुभा? बहु शोभनम्। कस्यां गुणा भूया सन्ति? छात्रायां गुणा भूया सन्ति। सर्वेपि वदन्तु हे छात्रे सर्वदा पठ। बहु शोभनं, सम्यक्, गच्छन्तु। साम्प्रतं सम्पन्ना इयं कक्षा। आगामि सप्ताहे पुनः मेलिष्यामः। तावत् पर्यन्तं नमस्कारः। गवीश सरल संस्कृत शिक्षणक्रमे सर्वासां विभक्तीनां ज्ञानेन मुदितास्मि अहम्। वस्तुतः अद्य वर्तन्ते मोदस्य नैकानि कारणानि, परं किं विस्मरसि विजेतुर्नामोद्घोषणम्? ओह, न जाने क्यों दर्शकाः, अस्य गीतस्य अनुवादकेषु अद्य विजयश्रिया राजते मुम्बईतः डॉक्टर स्वर्गकुमार मिश्रः। बहुशः वर्धापनानि महोदय। न जाने हम किं भवति जीवनेन सह तर्कितं चेतं निर्गतकस्मिन् स्मरति तत् पुनः शुद्धं शुद्धं वृतं न जाने हम। तदत्यात्मुहूर्तम् अस्तमितम् अतीतं वर्णमध्यपरिवर्त्य उन्मध्यति वितन्त्रं निर्व्याधिकस्य निमित्तं तदत्यात्मुहूर्तं विनत्वयमे नेत्रयो भ्रंसते स्वप्नसौध न जाने हम किं भवति जीवनेन सह अतर्कितं चेतं निर्गतकस्मिन् स्मरति तत् पुनः शुद्धं शुद्धं वृतं न जाने हम। अधुना नूतनस्पर्धायै किमानीतं भवत्या? आनीतं हम लाए हैं तूफान से किश्ती निकाल के इस देश को रखना मेरे बच्चों संभाल के। तुम ही भविष्य हो मेरे भारत विशाल के इस देश को रखना मेरे बच्चों संभाल के। दर्शकाः, अस्य गीतस्य गेयतानुकूलमौलिकानुवादः नवम्बर् मासस्य 21 दिनं यावत् अस्मभ्यं प्रेषणीयः। निर्णयोद्घोषणा तदनु 26 दिनाङ्के भविष्यति। गीतानुवादं प्रति भवतां प्रगाढाभिरुचिरिव प्रतिक्रियाज्ञापनरुचिरियं प्रस्फुटीभवति। कर्नाटकतः दीपा ब्रवीति। वार्तावली कार्यक्रमः अतीव सुष्ठु वर्तते। अहं नियमितरूपेण वार्तावलीं पश्यामि।
संस्कृतस्य नूतना वाहिनी भवतु, यया संस्कृताभ्यासः इतोपि द्रुततया भविष्यतीति निवेदयामि। अपि संस्कृतं सभ्यसमाजाय नितान्तमावश्यकम्। दर्शकवृन्दानां भवतां पत्राणि अस्मत्कृते ऊर्जाप्रदायकानि भवन्ति। सैषा ऊर्जा च प्रतिसप्ताहं प्राप्नुयाम, तदर्थं विनिवेद्यन्ते तत्र भवन्तो भवन्तः। आगामिनि सप्ताहे च पुनः नूतनं नैवेद्यमादाय उपस्थिताः भविष्यामः। भवेत् तावत् मङ्गलम्। नमो नमः। तदिदं नयनं तदेव प्रस्थानं